श्रीमदुग्रतारा हृदयस्तोत्रम्। श्रीशिव उवाच। शृणु पार्वति भद्रं ते लोकानां हितकारकं कथ्यते सर्वदा गोप्यं ताराहृदयमुत्तमम्। श्रीपार्वत्युवाच। स्तोत्रं कथं समुत्पन्नं कृतं केन पुरा प्रभो कथ्यतां सर्वसद्वृत्तं कृपां कृत्वा ममोपरि। श्रीशिव उवाच। रणे देवासुरे पूर्वं कृतमिन्द्रेण सुप्रिये दुष्टशत्रुविनाशार्थं बलवृद्धियशस्करम्। विनियोगः। ॐ अस्य श्रीमदुग्रतारा हृदयस्तोत्रमन्त्रस्य श्रीभैरवर्षिः, अनुष्टुप्छन्दः, श्रीमदुग्रतारा देवता, स्त्रीं बीजं, हूं शक्तिः, नमः कीलकं, सकलशत्रुविनाशार्थे पाठे विनियोगः। ॐ ध्यायेत् कोटिदिवाकरद्युतिनिभां बालेन्दुयुक्शेखरां रक्ताङ्गीं रसनां सुरक्तवसनां पूर्णेन्दुबिम्बाननां पाशं कर्तृमहाङ्कुशादिदधतीं दोर्भिश्चतुर्भिर्युतां नानाभूषणभूषितां भगवतीं तारां जगत्तारिणीं, तारां जगत्तारिणीम्। उग्रतारायै नमः। एवं ध्यात्वा शुभां तारां ततस्य हृदयं पठेत्। तारिणी तत्त्वनिष्ठानां सर्वतत्त्वप्रकाशिका रामा भिन्ना पराशक्तिः शत्रुनाशं करोतु मे। सर्वदा शत्रुसंरम्भे तारा मे कुरुतां जयम्। स्त्रीं त्रीं स्वरूपिणी देवी त्रिषु लोकेषु विश्रुता तव स्नेहान्मयाख्यातं न पैशून्यं प्रकाश्यताम्। शृणु देवि तव स्नेहात् तारानामानि तत्त्वतः वर्णयिष्यामि गुप्तानि दुर्लभानि जगत्त्रये। तारिणी तरला तारा त्रिरूपा तरणिप्रभा सत्त्वरूपा महासाध्वी सर्वसज्जनपालिका रमणीया रजोरूपा जगत्सृष्टिकरी परा तमोरूपा महामाया घोररावां भयानका रक्ताङ्गी रक्तवस्त्रा च रक्तमाला प्रशोभिता सिद्धिलक्ष्मीश्च ब्रह्माणि महाकाली महालया नामान्येतानि ये मर्त्सर्वदैकाग्रमानसाः प्रपठन्ति प्रिये तेषां किङ्करत्वं करोम्यहम्। तारां तारपरां देवीं तारकेश्वरपूजितां तारिणीं भवपाथोधेरुग्रतारां भजाम्यहम्। स्त्रीं ह्रीं हूं त्रीं फट् मन्त्रेण जलं जप्त्वाभिषेचयेत्। सर्वे रोगाः प्रणश्यन्ति सत्यं सत्यं वदाम्यहम्। त्रीं स्वाहान्तैर्महामन्त्रैश्चन्दनं साधयेत्ततः तिलकं कुरुते प्राज्ञो लोको वश्यो भवेत् प्रिये। स्त्रीं ह्रीं त्रीं स्वाहा मन्त्रेण श्मशानं भस्म मन्त्रयेत्। शत्रोर्गृहे प्रतिक्षिप्त्वा शत्रोर्मृत्यु भविष्यति। ह्रीं हूं स्त्रीं फडन्तमन्त्रैः पुष्पं संशोध्य सप्तधा। उच्चाटनं नयत्याशु रिपूणां नैव संशयः। स्त्रीं त्रीं ह्रीं मन्त्रवर्येण अक्षताश्चाभिमन्त्रिताः। तत्प्रतिक्षेपमात्रेण शीघ्रमायाति मानिनी। ॐ ह्रीं स्त्रीं हूं हंसः इति मन्त्रेण जप्तेन शोधितं कज्जलं प्रिये। तस्यैव तिलकं कृत्वा जगन्मोहं समाचरेत्। ताराया हृदयं देवी सर्वपापप्रणाशनं। वाजपेयादियज्ञानां कोटिकोटिगुणोत्तरम्। गङ्गादिसर्वतीर्थानां फलं कोटिगुणात् स्मृतम्। महादुःखे महारोगे सङ्कटे प्राणसंशये। महाभये महाघोरे पठेत् स्तोत्रं महोत्तमम्। सत्यं सत्यं मयोक्तं ते पार्वती प्राणवल्लभे। गोपनीयं प्रयत्नेन न प्रकाश्यमिदं क्वचित्। ॐ ध्यायेत् कोटिदिवाकरद्युतिनिभां बालेन्दुयुक्षेखरां रक्ताङ्गीं रसनां सुरक्तवसनां पूर्णेन्दुबिम्बाननां पाशं कर्तृमहाङ्कुशादिदधतीं दोर्भिश्चतुर्भिर्युतां नानाभूषणभूषितां भगवतीं तारां जगत्तारिणीं तारां जगत्तारिणीं उग्रतारायै नमः। एवं ध्यात्वा शुभां तारां ततस्य हृदयं पठेत्। तारिणी तत्त्वनिष्ठानां सर्वतत्त्वप्रकाशिका। रामा भिन्ना पराशक्तिः शत्रुनाशं करोतु मे। सर्वदा शत्रुसंरम्भे तारा मे कुरुतां जयम्। स्त्रीं त्रीं स्वरूपिणी देवी त्रिषु लोकेषु विश्रुता। तव स्नेहान्मयाख्यातं न पैशून्यं प्रकाश्यताम्। शृणु देवि तव स्नेहात् तारानामानि तत्त्वतः। वर्णयिष्यामि गुप्तानि दुर्लभानि जगत्त्रये। तारिणी तरला तारा त्रिरूपा तरणिप्रभा। सत्त्वरूपा महासाध्वी सर्वसज्जनपालिका। रमणीया रजोरूपा जगत्सृष्टिकरी परा। तमोरूपा महामाया घोररावां भयानका। रक्तांगी रक्तवस्त्रा च रक्तमाला प्रशोभिता। सिद्धिलक्ष्मीश्च ब्रह्माणि महाकाली महालया। नामान्येतानि ये मर्वदैकाग्रमानसाः। प्रपठन्ति प्रिये तेषां किङ्करत्वं करोम्यहम्। तारां तारपरां देवीं तारकेश्वरपूजितां। तारिणीं भवपाथोधेरुग्रतारां भजाम्यहम्। स्त्रीं ह्रीं हूं त्रीं फट् मन्त्रेण जलं जप्त्वाभिषेचयेत्। सर्वे रोगाः प्रणश्यन्ति सत्यं सत्यं वदाम्यहम्। त्रीं स्वाहान्तैर्महामन्त्रैश्चन्दनं साधयेत्ततः। तिलकं कुरुते प्राज्ञो लोको वश्यो भवेत् प्रिये। स्त्रीं ह्रीं त्रीं स्वाहा मन्त्रेण श्मशानं भस्म मन्त्रयेत्। शत्रोर्गृहे प्रतिक्षिप्त्वा शत्रोर्मृत्युभविष्यति। ह्रीं हूं स्त्रीं फडन्तमन्त्रैः पुष्पं संशोध्य सप्तधा। उच्चाटनं नयत्याशु रिपूणां नैव संशयः। स्त्रीं त्रीं ह्रीं मन्त्रवर्येण अक्षताश्चाभिमन्त्रिताः। तत्प्रतिक्षेपमात्रेण शीघ्रमायाति मानिनी। ॐ ह्रीं स्त्रीं हूं हंसः इति मन्त्रेण जप्तेन शोधितं कज्जलं प्रिये तस्यैव तिलकं कृत्वा जगन्मोहं समाचरेत्। ताराया हृदयं देवी सर्वपापप्रणाशनं वाजपेयादियज्ञानां कोटिकोटिगुणोत्तरम् गङ्गादिसर्वतीर्थानां फलं कोटिगुणात् स्मृतम्। महादुःखे महारोगे सङ्कटे प्राणसंशये महाभये महाघोरे पठेत् स्तोत्रं महोत्तमम्। सत्यं सत्यं मयोक्तं ते पार्वती प्राणवल्लभे गोपनीयं प्रयत्नेन न प्रकाश्यमिदं क्वचित्। ॐ ध्यायेत् कोटिदिवाकरद्युतिनिभां बालेन्दुयुक्षेखरां रक्ताङ्गीं रसनां सुरक्तवसनां पूर्णेन्दुबिम्बाननां पाशं कर्तृमहाङ्कुशादिदधतीं दोर्भिश्चतुर्भिर्युतां नानाभूषणभूषितां भगवतीं तारां जगत्तारिणीं तारां जगत्तारिणीं उग्रतारायै नमः। एवं ध्यात्वा शुभां तारां ततस्य हृदयं पठेत्। तारिणी तत्त्वनिष्ठानां सर्वतत्त्वप्रकाशिका रामा भिन्ना पराशक्तिः शत्रुनाशं करोतु मे। सर्वदा शत्रुसंरम्भे तारा मे कुरुतां जयम्। स्त्रीं त्रीं स्वरूपिणी देवी त्रिषु लोकेषु विश्रुता तव स्नेहान्मयाख्यातं न पैशून्यं प्रकाश्यताम्। शृणु देवि तव स्नेहात् तारानामानि तत्त्वतः वर्णयिष्यामि गुप्तानि दुर्लभानि जगत्त्रये। तारिणी तरला तारा त्रिरूपा तरणिप्रभा सत्त्वरूपा महासाध्वी सर्वसज्जनपालिका रमणीया रजोरूपा जगत्सृष्टिकरी परा तमोरूपा महामाया घोररावां भयानका रक्तांगी रक्तवस्त्रा च रक्तमाला प्रशोभिता सिद्धिलक्ष्मीश्च ब्रह्माणि महाकाली महालया नामान्येतानि ये मर्त्तवदैकाग्रमानसाः प्रपठन्ति प्रिये तेषां किङ्करत्वं करोम्यहम्। तारां तारपरां देवीं तारकेश्वरपूजितां तारिणीं भवपाथोधेरुग्रतारां भजाम्यहम्। स्त्रीं ह्रीं हूं त्रीं फट् मन्त्रेण जलं जप्त्वाभिषेचयेत्। सर्वे रोगाः प्रणश्यन्ति सत्यं सत्यं वदाम्यहम्। त्रीं स्वाहान्तैर्महामन्त्रैश्चन्दनं साधयेत्ततः तिलकं कुरुते प्राज्ञो लोको वश्यो भवेत् प्रिये। स्त्रीं ह्रीं त्रीं स्वाहा मन्त्रेण श्मशानं भस्म मन्त्रयेत्। शत्रोर्गृहे प्रतिक्षिप्त्वा शत्रोर्मृत्यु भविष्यति। ह्रीं हूं स्त्रीं फडन्तमन्त्रैः पुष्पं संशोध्य सप्तधा उच्चाटनं नयत्याशु रिपूणां नैव संशयः। स्त्रीं त्रीं ह्रीं मन्त्रवर्येण अक्षताश्चाभिमन्त्रिताः तत्प्रतिक्षेपमात्रेण शीघ्रमायाति मानिनी। ॐ ह्रीं स्त्रीं हूं हंसः इति मन्त्रेण जप्तेन शोधितं कज्जलं प्रिये। तस्यैव तिलकं कृत्वा जगन्मोहं समाचरेत्। ताराया हृदयं देवी सर्वपापप्रणाशनम्। वाजपेयादियज्ञानां कोटिकोटिगुणोत्तरम्। गङ्गादिसर्वतीर्थानां फलं कोटिगुणात् स्मृतम्। महादुःखे महारोगे सङ्कटे प्राणसंशये। महाभये महाघोरे पठेत् स्तोत्रं महोत्तमम्। सत्यं सत्यं मयोक्तं ते पार्वती प्राणवल्लभे। गोपनीयं प्रयत्नेन न प्रकाश्यमिदं क्वचित्। ॐ ध्यायेत् कोटिदिवाकरद्युतिनिभां बालेन्दुयुक्षेखरां रक्ताङ्गीं रसनां सुरक्तवसनां पूर्णेन्दुबिम्बाननां पाशं कर्तृमहाङ्कुशादिदधतीं दोर्भिश्चतुर्भिर्युतां नानाभूषणभूषितां भगवतीं तारां जगत्तारिणीं तारां जगत्तारिणीं उग्रतारायै नमः। एवं ध्यात्वा शुभां तारां ततस्य हृदयं पठेत्। तारिणी तत्त्वनिष्ठानां सर्वतत्त्वप्रकाशिका। रामा भिन्ना पराशक्तिः शत्रुनाशं करोतु मे। सर्वदा शत्रुसंरम्भे तारा मे कुरुतां जयम्। स्त्रीं त्रीं स्वरूपिणी देवी त्रिषु लोकेषु विश्रुता। तव स्नेहान्मया ख्यातं न पैशून्यं प्रकाश्यताम्। शृणु देवि तव स्नेहात् तारानामानि तत्त्वतः। वर्णयिष्यामि गुप्तानि दुर्लभानि जगत्त्रये। तारिणी तरला तारा त्रिरूपा तरणिप्रभा। सत्त्वरूपा महासाध्वी सर्वसज्जनपालिका। रमणीया रजोरूपा जगत्सृष्टिकरी परा। तमोरूपा महामाया घोररावां भयानका। रक्ताङ्गी रक्तवस्त्रा च रक्तमाला प्रशोभिता। सिद्धिलक्ष्मीश्च ब्रह्माणि महाकाली महालया। नामान्येतानि ये मर्वदैकाग्रमानसाः। प्रपठन्ति प्रिये तेषां किङ्करत्वं करोम्यहम्। तारां तारपरां देवीं तारकेश्वरपूजितां। तारिणीं भवपाथोधेरुग्रतारां भजाम्यहम्। स्त्रीं ह्रीं हूं त्रीं फट् मन्त्रेण जलं जप्त्वाभिषेचयेत्। सर्वे रोगाः प्रणश्यन्ति सत्यं सत्यं वदाम्यहम्। त्रीं स्वाहान्तैर्महामन्त्रैश्चन्दनं साधयेत्ततः। तिलकं कुरुते प्राज्ञो लोको वश्यो भवेत् प्रिये। स्त्रीं ह्रीं त्रीं स्वाहा मन्त्रेण श्मशानं भस्म मन्त्रयेत्। शत्रोर्गृहे प्रतिक्षिप्त्वा शत्रोर्मृत्यु भविष्यति। ह्रीं हूं स्त्रीं फडन्तमन्त्रैः पुष्पं संशोध्य सप्तधा। उच्चाटनं नयत्याशु रिपूणां नैव संशयः। स्त्रीं त्रीं ह्रीं मन्त्रवर्येण अक्षताश्चाभिमन्त्रिताः। तत्प्रतिक्षेपमात्रेण शीघ्रमायाति मानिनी। ॐ ह्रीं स्त्रीं हूं हंसः इति मन्त्रेण जप्तेन शोधितं कज्जलं प्रिये। तस्यैव तिलकं कृत्वा जगन्मोहं समाचरेत्। ताराया हृदयं देवी सर्वपापप्रणाशनम्। वाजपेयादियज्ञानां कोटिकोटिगुणोत्तरम् गङ्गादिसर्वतीर्थानां फलं कोटिगुणात् स्मृतम्। महादुःखे महारोगे सङ्कटे प्राणसंशये महाभये महाघोरे पठेत् स्तोत्रं महोत्तमम्। सत्यं सत्यं मयोक्तं ते पार्वती प्राणवल्लभे गोपनीयं प्रयत्नेन न प्रकाश्यमिदं क्वचित्। ॐ ध्यायेत् कोटिदिवाकरद्युतिनिभां बालेन्दुयुक्शेखरां रक्ताङ्गीं रसनां सुरक्तवसनां पूर्णेन्दुबिम्बाननां पाशं कर्तृमहाङ्कुशादिदधतीं दोर्भिश्चतुर्भिर्युतां नानाभूषणभूषितां भगवतीं तारां जगत्तारिणीं तारां जगत्तारिणीं उग्रतारायै नमः। एवं ध्यात्वा शुभां तारां ततस्य हृदयं पठेत्। तारिणी तत्त्वनिष्ठानां सर्वतत्त्वप्रकाशिका रामा भिन्ना पराशक्तिः शत्रुनाशं करोतु मे। सर्वदा शत्रुसंरम्भे तारा मे कुरुतां जयम्। स्त्रीं त्रीं स्वरूपिणी देवी त्रिषु लोकेषु विश्रुता तव स्नेहान्मयाख्यातं न पैशून्यं प्रकाश्यताम्। शृणु देवि तव स्नेहात् तारानामानि तत्त्वतः वर्णयिष्यामि गुप्तानि दुर्लभानि जगत्त्रये। तारिणी तरला तारा त्रिरूपा तरणिप्रभा सत्त्वरूपा महासाध्वी सर्वसज्जनपालिका रमणीया रजोरूपा जगत्सृष्टिकरी परा तमोरूपा महामाया घोररावां भयानका रक्तांगी रक्तवस्त्रा च रक्तमाला प्रशोभिता सिद्धिलक्ष्मीश्च ब्रह्माणि महाकाली महालया नामान्येतानि ये मर्त्र्वदैकाग्रमानसाः प्रपठन्ति प्रिये तेषां किङ्करत्वं करोम्यहम्। तारां तारपरां देवीं तारकेश्वरपूजितां तारिणीं भवपाथोधेरुग्रतारां भजाम्यहम्। स्त्रीं ह्रीं हूं त्रीं फट् मन्त्रेण जलं जप्त्वाभिषेचयेत्। सर्वे रोगाः प्रणश्यन्ति सत्यं सत्यं वदाम्यहम्। त्रीं स्वाहान्तैर्महामन्त्रैश्चन्दनं साधयेत्ततः तिलकं कुरुते प्राज्ञो लोको वश्यो भवेत् प्रिये। स्त्रीं ह्रीं त्रीं स्वाहा मन्त्रेण श्मशानं भस्म मन्त्रयेत्। शत्रोर्गृहे प्रतिक्षिप्त्वा शत्रोर्मृत्यु भविष्यति। ह्रीं हूं स्त्रीं फडन्तमन्त्रैः पुष्पं संशोध्य सप्तधा उच्चाटनं नयत्याशु रिपूणां नैव संशयः। स्त्रीं त्रीं ह्रीं मन्त्रवर्येण अक्षताश्चाभिमन्त्रिताः तत्प्रतिक्षेपमात्रेण शीघ्रमायाति मानिनी। ॐ ह्रीं स्त्रीं हूं हंसः इति मन्त्रेण जप्तेन शोधितं कज्जलं प्रिये तस्यैव तिलकं कृत्वा जगन्मोहं समाचरेत्। तारायाः हृदयं देवी सर्वपापप्रणाशनं वाजपेयादियज्ञानां कोटिकोटिगुणोत्तरं गङ्गादिसर्वतीर्थानां फलं कोटिगुणात् स्मृतम्। महादुःखे महारोगे सङ्कटे प्राणसंशये। महाभये महाघोरे पठेत् स्तोत्रं महोत्तमम्। सत्यं सत्यं मयोक्तं ते पार्वती प्राणवल्लभे। गोपनीयं प्रयत्नेन न प्रकाश्यमिदं क्वचित्। इति श्रीभैरवीतन्त्रे शिवपार्वतीसंवादे श्रीमदुग्रताराहृदयस्तोत्रम्। श्री उग्रतारार्पणमस्तु।